अनंत संसार समुद्रतार नौकायिताभ्यं गुरुभक्तिदाभ्यं वैराग्य साम्राज्य दपूजनाभ्यं नमो नमस्ते गुरुपादुकाभ्यं नमो नमस्ते गुरुपादुकाभ्यं नमो नमस्ते गुरुपादुकाभ्यं। कवित्वारा सिनिसाकराभ्यं दुर्भाग्यवादा बुधमालिकाभ्यं दूरीकृतानम्र विपत्तिताभ्यं नमो नमस्ते गुरुपादुकाभ्यं नमो नमस्ते गुरुपादुकाभ्यं नमो नमस्ते गुरुपादुकाभ्यं। नताययो श्री प्रतितं समेयो कदाचित् प्यासो दरिद्रवया मुखाश्च वाच शपितं हिताभ्यं नमो नमस्ते गुरुपादुकाभ्यं नमो नमस्ते गुरुपादुकाभ्यं नमो नमस्ते गुरुपादुकाभ्यं।